हरि ओं मारिजं वाजं प्रपदे मनोजजुः प्रपदे सामं प्राणं प्रपदे चक्षुः सूत्रं प्रपदे बागोजः सौजो मे प्राणापानं जन्मे छिद्रं चक्षुः हृदयस्य मनसो वातितरणं बृहस्पतिर्मे तददातु सन्नो भवतु भुवनस्पतिः भूर्भुवः स्वः कया नक्षत्रा उपरूपी सदा प्रद सका कया सचिष्टया वताकस्तात् सतुमदानं मकुं विसुमसदन्त सह दृढाचिता चिदारुजेव सुअभिपणः सखीनां विता चरित्रीणां मोसतं भवासुद्विवेक्यातं रघुत्या विष्णुन्दसे प्रखन्नो कया स्तोत्रभ्यः इन्द्रो विश्वसदा यदि सन्नो असुतिपदे सञ्चतुपदे सन्नो मित्रः संवरुणः सन्नो भावतर्जमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्माः सन्नो वातः भवतागुं सन्नस्य वधूसूर्यः सन्नः ददेवः प्रजन्नो ऐवर्खलुहान् सम्भवतुरा सगुम्रान्तिः प्रदीयताम् सन्न इन्द्राग्नि भवतां भोभिः सन्न इन्द्रावरुणाराधभ्य सन्न इन्द्राभूखडावाज ददातु समिन्द्रः सोमा सौविदाय संयोः सन्नो देवी रविष्टयाभो बन्धुपीतयञ्जुरविश्रवन्तु नः स्योना प्रतिवरो नक्त्राणि विज्ञेचार सर्वसत्ताः आपुष्टामयो वसान ऊजे ददातनो महेरणाय चक्षसि यो वः शिवतमूलसत्तस्य वाजयते हरः औषधीर्यो मात्रः तस्मा अरङ्गमावो यशचाय जन्मता आभुजता जन आभुजनथा चनः देवः शान्तिरन्धरक्षुकं शान्तिर्वृदपि शान्तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्भूम शान्तिः सर्वं शान्तिः शान्तिरेव शान्तिः सा मा शान्तिरेति द्रते द्रवं हमामृतस्मा चक्वा सर्वाणि भूतानि समीक्षन्तां मृततां चक्वा सर्वाणि भूतानि समीक्ष्य मृतक्षा समीक्षामहे द्रते द्रवं हमायोक्ते छन्दसि जिज्ञासं योक्ते छन्दसि जिज्ञासं मो नमस्ते हरसे सोचिके नस्ते अस्वचिके अन्यास्ते अस्मत्पन्तु हेतयः पावको अस्मभ्यगुं शिवो नमस्ते अस्य विद्युते नमस्ते स्तनयत्रवि नमस्ते भगवान सुजतः स्वाहा समीहसे यतोजतः समीहसे ततो नो अवय गुरु सन्नः गुरु प्रजापयो वैन्नः वशुभ्यः सुमित्रियानापवो गदयः सन्तु त्रिमित्र्यास्तस्मै सन्तु जो स्वां देशु च वयं दिग्मातदेवतं पुरुषा शुक्रं चरदा वशीम शरदः सदं जीवेव सदा सदगुं सर्वयां सदा सदं प्रभां सदा शतमदीनाः श्याम सर्वदा शतं भुज सर्वदा शतातो हरि ओम मा स्वस्ति न इन्द्रो वृद्धशवाः स्वस्ति नः भूगा विश्ववेदाः स्वस्ति नस्तारिक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पति ददातु वयः पृथिव्यां वयो गति गुभयो दिवन्तरिक्षे वयोदाः वयस्पतिः प्रतिशा सन्तुमयं मो विष्णुराडपसि विष्णुः सत्यसो विष्णुः सूरसि विष्णु धुवसि विष्णुमसि विष्णुमित्वा अग्निर्देवता वातो देवता सूर्यो देवता चंद्रमा देवता वसवो देवता रुद्रा देवता दित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पति देवतेन्द्रो देवता वरुण देवता हाथ जोड़ दीजिए ओम सद्यो जातम प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाते भवे भवस्वमां भूद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वोदमनाय नमो मनोन्मनाय नमः अघोरेभ्यो घोरेभ्यो घोर घोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्त्रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मोऽधिपतिर्ब्रह्मा शिवो मे तस्वदाशिवम् ॐ शिवो नामास्ति पिता नमस्ते अस्तु मामाहि गुंसेः निवर्तजाम्याजुखिन्नाद्याय प्रजननाय राजस्तोखाय सुप्रजास्माय सुवीर्याय विश्वानि देव सवितर्दुरितानि परास्वचत्रं तन्न आशुभो देवः शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सा मा शान्तिरेति सर्वे गाम्बाय गाविदानं रसो स्वाद सर्वे गावेन मेतद्विदानं रसेना विकिञ्चति शान्ति शान्ति शान्तिः सुशान्तिः सर्वारिष्ट शान्तिः अनयो रुद्राभिषेकरण भवानी शङ्कर रुद्रप्रियतां नमो साम्ब सदाशिवार्पणमस्तु।